श्रीः श्रीमते रामानुजाय नमः श्रीमते निगमान्तमहादेशिकाय नमः श्रीरङ्गनाथदिव्यमणिपादुकाभ्यां नमः श्रीकवितार्किकसिंहस्य सर्वदन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतेषु श्रीरङ्गनाथपादुकासहस्रे प्रभावबद्धी तृतीया श्रीरङ्गरामानुजमहादेशिकाय नमः श्रीमान् वेङ्कटनाचार्यकविदार्घिगकेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि वन्दे दत्रङ्गनादस्य मान्यं पादुगयोर्युगं उन्नतानामवनदी नदानां यत्र चोन्नतिः निःशेषमम्बरलदं यदि भत्रिका स्यात् सप्तार्णवी यदि समेध्य मषि भवित्री सहस्रवदनपुरुषस्वयं चेत् लिख्येदरङ्गपदिपादुकयो प्रभावमणगुदूहलिनानि भराश्रुति भवेन महर्षिणायत् व्यासेन यच्च मधुसूदनपादरक्षे द्विसक्षुषि त्वदनुभावमवेक्षितुं नः प्रत्यक्षयन्ति परिशोद्धतियो यदावत् रामायणे रघुपुरन्दरपादरक्षे शश्वत्प्रभञ्जितमिदं परयैव वृत्या संक्षेभविस्तरदशासु तवानुभावम् अल्पसृदैरभिजनैरनुमीयसे त्वं रङ्गेशपातु नियतं निगमोपगीता सारं ब्रह्मयितुं प्रणीतं रामायणं तव महिम्नि यदप्रमाणं तिष्ठन् दुहृदयस्ततो विमहितं जागर्दितपादुके तदातृप्रधनाय तावकगुणक्रामाय रामायणं यस् सीधरविन्दसंभव बधु मञ्जिरसिञ्जिरा सिञ्जरव स्पर्धा दुर्तरपादभत्त भक्तिब्रह्म गविः जडाभाटी सनिडस्फुर चूडारबधवासना परिमळस्या निस्तुमपादुघे रङ्गक्षोणिपृदङ्क्रि बद्मयुकलि पूर्णप्रभत्ते बलम् निश्चिन्मन्ति विभत् चित्समतनानित्यं यदुक्तं सनं मादर् माधवपादुके तव गुणान् कस्तोतुमस्तो गतिः कोटिरेषु प्रणयिनां सेवाक्षने स्वर्गिणाम् अन्योन्यं क्षिपदामघं प्रथमिका सम्मदगोलाघलं विष्वक्तेन विहारवेद्रलधिका कम्बच्चिराल् लुम्बती योषिद्बोधत् पृशन्त्यपोडसगढ स्थिमाणि वैमानि गस् रोदस्मिन्यु बलम्बनानि पसितोतञ्जत्परीक्षिन्ति च दूत्यादिष्वभि दुर्वचानि पदयोः कृत्यानि मद्वेवयत् तदेतप्रणयं तदेव चरणत्राणं वृणेरङ्गिनः कवितार्किकसिंहाय कल्याणगुणशालिनी श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः अडियेन् रामानुजदासन् लोका समस्ता सुखिनो भवन्तु सर्वे जनाः सुखिनो भवन्तु